आतिथेयः सर्वेपि समागच्छन्तः सन्ति। कृपया सर्वेपि उत्तिष्ठन्तु इति प्रार्थना। स्वायामेव दिशि रुद्रं निरवदयते रुद्रो वा पशुकाया आहुस्तेन तिष्ठता असौ ते पशुर्निर्दिशेत्यं दृश्यात् तमेव द्वेष्टि तमस्मै पशुर्निर्दिशति दृश्यात् आकृत्ते पशुर्य ब्रूयात् न ग्राह्यान् पशून्हनस्ति नारण्यान् चतुष्पथे जुहोति अग्निवत्येव जुहोति खलु तमेनैव होतव्यम् पञ्चतमेव रुद्रं निरवदयते कामेन कामेन पर्जन्यो वर्जतु फलिन्यो नवोषधयः पच्यन्ताय योगक्षेमो नः कल्पताम्। हरिः अधुना अधुना राष्ट्रगानं भवति। कृपया सर्वे उत्तिष्ठन्तु। अब राष्ट्रगान होगा, सब खड़े रहे। अधुना राष्ट्रगानम। तो वैदिक मंगलाचरण प्रस्तुति है तो वेद पंडित से अनुरोध है। श्री गुरुभ्यो नमः। हरिः ओम। आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामा राष्ट्रे राजन्यः शूरा इषव्योतिव्याधीमहारथो जायताम् दोग्ध्री धेनुर्वोल्हा नड्वानासु सप्तिः पुरन्धर्योषा जिष्णुराथेष्ठाः सभेयो युवा यजमानस्य वीरो जायताम् निकामे निकामे नः पर्जन्यो वर्षतु फलावत्यो न ओषाधयः पच्यन्ताम् योगक्षेमो नः कल्पताम्। हरिः ओम। स्वागत भाषणार्थम कुलपतिन जीएसआर कृष्णमूर्ति महोदयान अनुरुन्धे। वाणीं भजत गैर्वाणीं विश्वविद्यालय तृतीय दीक्षांत समारोहे समागतेभ्यः सर्वेभ्यः स्वागतम् अभिनन्दनं करोमि। भारतस्य उपराष्ट्रपतयः महामान्याः जगदीप धनकड़ महाभागाः मुख्यातिथ्येन आगताः इति हर्षस्योल्लासः। उपराष्ट्रपतीनां
आगमनस्य अस्याः संस्थायाः विकासस्य च कोऽपि आन्तरिकः सम्बन्धो वर्तते। अस्य विश्वविद्यालयस्य शिलान्यासकाराः उपराष्ट्रपतयः तदानीन्तनाः डॉक्टर सर्वेपल्ली राधाकृष्णन् महोदयाः, मानसी विश्वविद्यालयत्वेन उद्घोषणाकाराः श्री आर वेंकटरामन् वर्याः, संवर्धनकाराः श्री शंकरदयाल शर्माणः। ते सर्वेपि राष्ट्रपतयः संजाता। तस्मिन्नेव क्रमे सम्प्रति विश्वविद्यालये ये समागताः इति महान् मोदः प्रमोदः आनन्दः। एते च राजस्थाने जाताः कृषकपुत्राः, महाप्रतिभाशालिनः, न्यायवादिनः, निष्पक्षपातिनः, विधायकाः, सांसदाः, मन्त्रिणः, प्रजापालकाः, राज्यपालाः भूत्वा अधुना उपराष्ट्रपतिं पदं विभूष्य अस्मान् विष्णुरिव परिपालयन्ति। नाविष्णुः पृथ्वीपतिः इति वचनात् श्रीमन्तः विष्णुस्वरूपाः डॉक्टर सुदेश धनकड़ महोदयाः लक्ष्मीस्वरूपाः। तेभ्यः आर्द्रं स्वागतं वितरति अयं विश्वविद्यालयः। अस्य समारोहस्य अध्यक्षाः तेजोमार्गं दर्शयन्तः अस्माकं कुलाधिपतयः अनुशासनप्रियाः पद्मभूषणभाजः श्रीमन्तः नीलामङ्गलं गोपालस्वामी महाभागाः समागताः। तेषां मार्गदर्शने अयं विश्वविद्यालयः पुरोगतिं गतः, गच्छति, गमिष्यति च। तत्र वैदेशिकछात्राणाम् अध्ययनं, फ्रेंच संस्थया सह सम्बन्धः, नूतनभवनानां निर्माणं, मातृकाणां छायीकरणं, पंचमहाकाव्यानां सरलव्याख्यानरूपेण अन्तर्जालसमावेशः, एवं रूपेण अयं विश्वविद्यालयः सर्वतोमुखविकासं प्राप्नोति। तेभ्यः आर्द्रं स्वागतं करोमि। विशिष्ट अतिथिभ्यः शान्तनु भट्टाचार्येभ्यः, महामहोपाध्याय साधु भद्रेश स्वामीवर्येभ्यः अन्तर्जालमाध्यमेन सम्पुष्टाः भवन्ति। एवं च विविध संस्थानां कुलपतयः, कुलाधिपतयः, निदेशकाः, वरिष्ठाचार्याः, स्वर्णपदकदातारः, वदान्यशेखराः, उपाधिधारिणः, पत्रकारबान्धवाः सर्वेभ्यः स्वागतं करोमि। अस्माकं सर्वपरिषत् सदस्याः, शिक्षणेतर सदस्याः सर्वेपि अभिनन्दनीयाः। श्री वेंकटेशाय मंगलम्। संप्रति महामहोपाध्यायानां पूज्यचरणानां साधु भद्रेशदास स्वामिनां संदेशं शृणुमः। अब महामहोपाध्याय पूज्यचरण साधु भद्रेश स्वामी जी का संदेश को सुनेंगे। श्री गुरुभ्यो नमः। हरि ओम। परमादरणीयाः भव्य भारतस्य उपराष्ट्रपतयः श्री जगदीप धनखड़ महोदयाः, अस्य विश्वविद्यालयस्य कुलाधिपतयः पद्मभूषण भूषिताः श्री एन गोपालस्वामी वर्याः, अस्य विश्वविद्यालयस्य कुलपतयः GSR कृष्णमूर्ति महोदयाः, IISER निदेशकाः आचार्य शान्तनु भट्टाचार्याः, अध्यापकाः, छात्राश्च सर्वेभ्यो नमो नमः। विश्वविद्यालयस्य फलश्रुतेः अयं दिवसः। अद्य भव्य भारतस्य उपराष्ट्रपतयः अत्र समागताः। अतीव आनन्दस्य अयं विषयः। अनेन अस्माकं प्रेरणा सञ्जाता। अयं विश्वविद्यालयः विश्वविख्यातः। अत्र संस्कृतमाध्यमेन अध्ययन अध्यापनं भवति। सम्पूर्ण विश्वतः छात्राः अत्र आगच्छन्ति। अत्र अस्माकं ये कुलाधिपतयः सन्ति तेषाम् अतीव उत्साहः वर्तते अस्य विश्वविद्यालयस्य प्रगत्यर्थम्। अस्माकं ये कुलपतयः सन्ति तेपि अतीव उत्साहिनः। नूतनाः प्रकल्पाः तैः क्रियन्ते। तत्रापि विशेषतः अत्र अक्षरपुरुषोत्तमदर्शनस्य अध्ययनम् अध्यापनं भविष्यति इति अतीव सन्तोषस्य विषयः। अद्य ये केपि स्नातकोत्तर विद्यावारिधि स्वर्णपदकधारिणः सन्ति तेषां सर्वेषाम् अभिनन्दनं करोमि। इतोपि अग्रे अस्य विश्वविद्यालयस्य ख्यातिः भवेत्, सर्वेषां छात्राणां मार्गः प्रशस्तः भवेत् इति अहम् अक्षरधाम पक्षतः प्रार्थये। पुनरपि अस्मिन् पर्वणि भव्य भारतस्य उपराष्ट्रपतयः समागताः।
इति अतएव आनंदम अनुभवामि, प्रणमामि, विरमामि च। मान्याः कुलाधिपतयः, अहं तृतीय दीक्षांत समारोहस्य आरंभस्य उद्घोषणं कर्तुम् अनुरुन्धे। अहं राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन तृतीय दीक्षांत समारोहस्य आरंभस्य उद्घोषणं करोमि। सर्वे स्नातका उत्तिष्ठन्तु, स्वर्णपदकभाजश्च उत्तिष्ठन्तु। मान्याः कुलाधिपतयः, तृतीय दीक्षांत समारोहे शास्त्री, आचार्य, शिक्षाशास्त्री, शिक्षाचार्य, डिप्लोमा, विद्यावारिधि उपाधीन् प्राप्तवतां 84,80,500 संख्याकानां स्वर्णपदकभाजान् च उपस्थापनं करोमि। एते च स्वयोग्यतानुसारं तत् उपाधीन् स्वर्णपदकानि च प्राप्तवन्तः। अनुरुन्धे एतु एतेषाम् उपाधिस्वर्णपदक स्वीकाराय अनुमन्यन्ताम् इति। अहं राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन शास्त्री, आचार्य, शिक्षणशास्त्री, शिक्षाचार्य, डिप्लोमा, विद्यावारिधि उपाधीन् प्राप्तवन्तः स्वर्णपदकभाजश्च अनुमन्ये। एते च आजीवनम् इमान् उपाधीन् स्वर्णपदकानि च धारयन्तः एतद्योग्यतां संवर्धयेयुः इति आशासे। सर्वे स्नातकाः स्वर्णपदकभाजश्च उपविशन्तु। विशिष्ट स्वर्णपदकभाजः उपस्थापयितुम् अहं कुलसचिवाम् अनुरुन्धे। एवं माननीय मुख्यातिथि उपराष्ट्रपति महोदय जी से स्वर्ण पदक प्रदान करने हेतु सविनय प्रार्थना है। आर यशवंत श्री साई दीक्षित, शंकर दयाल शर्मा गोल्ड मेडल फॉर आचार्य ओवरऑल परफॉर्मेंस, भगवान श्री स्वामीनारायण गोल्ड मेडल, NSU गोल्ड मेडल। जी सुरेश कृष्णा, श्रीमती शेषारत्नम and Professor K दक्षिणामूर्ति गोल्ड मेडल, श्री नीलम राजु वेंकट नरसिम्हाराव नीलम राजु भानुमति गोल्ड मेडल, श्री अप्पय्य दीक्षितर कैश प्राइज 5000, महामहोपाध्याय मद्दुलपल्ली माणिक्य शास्त्री गोल्ड मेडल, NSU गोल्ड मेडल। सुरेश कृष्णा,
నెక్స్ట్ మైత్రేయి ఆర్య, శ్రీమతి రాజరాజేశ్వరి, మహామహోపాధ్యాయ ప్రాచార్య శలాక రఘునాథ శర్మ గోల్డ్ మెడల్. మహామహోపాధ్యాయ వాగీష బ్రహ్మశ్రీ పేరి సూర్యనారాయణ శాస్త్రి క్యాష్ అవార్డ్ 5000. శ్రీ నాగేశ్వరరావు, శ్రీ ఎస్ పుష్పలత మెమోరియల్ క్యాష్ ప్రైజ్ 5000. ప్రొఫెసర్ వి మురళీధర్ శర్మ యువ ప్రతిభ మెమోరియల్ అవార్డ్ క్యాష్ ప్రైజ్, ఎన్ఎస్యు గోల్డ్ మెడల్. श्याम सुंदर अधिकारी आचार्य टॉपर कुलाधिपति स्वर्ण पदक श्री वनमामलई रामानुज जीयर स्वामी गोल्ड मेडल. श्रीमती एसबी विजयलक्ष्मी, श्री एसबी रघुनाथाचार्य गोल्ड मेडल, एनएसयू गोल्ड मेडल. ग्रीष्मा एमएस आचार्य रामानुज देवनाथन मेमोरियल गोल्ड मेडल. आचार्य चंद्रशेखर पांडे मेमोरियल कैश प्राइज 11,000. प्रोफेसर वी मुरलीधर शर्मा युव प्रतिभा मेमोरियल गोल्ड मेडल कैश प्राइज, एनएसयू गोल्ड मेडल. आर हरिप्रिया, श्री రామానుజాచార్యులు గోల్డ్ మెడల్. మహామహోపాధ్యాయ మద్దులపల్లి మాణిక్య శాస్త్రి గోల్డ్ మెడల్, ఎన్ఎస్యు గోల్డ్ మెడల్. శ్రీ ఉన్నవశ్రీ వెంకట నాగశైలజ టిటిడి గోల్డ్ మెడల్, శ్వేత ఆకెల్ల గోల్డ్ మెడల్, ఎన్ఎస్యు గోల్డ్ మెడల్. మణివన్నన్ భానుజ ఎన్ఎస్యు గోల్డ్ మెడల్, బిఏ ఆనర్స్. भरत शर्मा, श्री आचार्य विनोबा भावे सर्वमंगल गोल्ड मेडल प्राक्षाश्री ओवरऑल. डॉक्टर एम अनंत शयनम अयंगार कैश प्राइज 5,000. इंदुकूरी नागपोषिका डॉक्टर अरलकट्टी एंडोमेंट कैश प्राइज 500. नवजीवन अवार्ड गोल्ड मेडल शिक्षा शास्त्री ओवरऑल, एनएसयू गोल्ड मेडल. सर्वे स्नातकाः उपाधिपाधिश्च उत्तिष्ठन्तु।
सर्वे स्नातकाः उपाधिभाजिश्च उत्तिष्ठन्तु। अहमेवम् उपदिशामि। सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः। प्रतिजाने। सत्यान्न प्रमितव्यं, धर्मान्न प्रमितव्यं, कुशलान्न प्रमितव्यं, भूतेन प्रमितव्यं, स्वाध्याय प्रवचनाभ्यान्न प्रमितव्यं, देवपितृकार्याभ्यान्न प्रमितव्यं। प्रतिजाने। मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। यान्यनवद्यानि कर्माणि तानि सेवितव्यानि, नो इतराणि। यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि, नो इतराणि। प्रतिजाने। एष आदेशः, एष उपदेशः, एषा वेदोपनिषत्, एतदनुशासनं यमुपासितव्यं, एवं चैतदुपास्यं। शिवावः सन्तु पन्थानः। सर्वे स्नातकाः उपाधिभाजिश्च उपविशन्तु। सम्प्रति विश्वविद्यालयस्य मान्यान् कुलाधिपतीन् पद्मभूषणभूषितान् तत्र भवतः श्रीमतः नीडामङ्गलं गोपालस्वामिवर्यान् अध्यक्षीयं भाषणं विधातुम् अनुरुन्धे। श्री वेंकटेश चरणों शरणं प्रपद्ये। ओम नमो वेंकटेशाय। वेदिकायां समुस्थिताः मान्याः भारतस्य उपराष्ट्रपतयः श्री जगदीप धनखड़ महाभागाः, अस्मिन् कार्यक्रमे समुपस्थिताः भारतीय विज्ञान शिक्षा अनुसंधान संस्थानस्य निदेशकाः शान्तनु भट्टाचार्य महाभागाः, अस्य विद्यालयस्य मान्याः कुलपतयः आचार्य GSR कृष्णमूर्ति महोदयाः, अन्ये अस्य विश्वविद्यालयस्य सदस्याः सर्वेभ्यः मम शुभ अभिनन्दनानि। अस्माकं विद्यालयस्य अस्य तृतीय दीक्षान्तसमारोहस्य शुभावसरे माननीयाः भारतस्य उपराष्ट्रपतयः दीक्षान्तभाषणं विधातुम् अङ्गीकृतवन्तः इति तेभ्यः हार्दिकं स्वागतं धन्यवादार्पणं च वितनोमि। एवमेव श्रीमत्या सुदेशधनखड़ महोदयायाः स्वामी भद्रेशदास महोदयस्य च स्वागतं करोमि। मान्याः अस्माकम् उपराष्ट्रपतिमहाभागाः समतायाः, मानवतायाः, संवेदनशीलतायाः च दृढपक्षधराः सन्ति। ईदृशानां महानुभावानाम् अमूल्यानि वचनानि श्रोतुं वयं सर्वे प्रतीक्षारताः स्मः। ये छात्राः स्नातकपदवीं प्राप्तवन्तः तेषां सर्वेषाम् अहम् एतस्मिन् अवसरे अभिनन्दनं करोमि। अध्ययनस्य उत्कर्षेण ये पदकं पुरस्कारं च प्राप्तवन्तः तेभ्यः मम विशेष आशंसाः अभिनन्दनानि च। 2022-23 शैक्षणिकवर्षे राष्ट्रीयमूल्याङ्कनप्रत्यायनपरिषदा अस्माकं विश्वविद्यालयः ये श्रेण्या प्रत्यायितः इति प्रमोदस्य विषयः। येषाम् अध्यापकानां कर्मचारिणां च परिश्रमेण एतत् समभवत्, तान् अभिनन्दामि। प्रतिवर्षम् अस्य गुणस्तरस्य निर्वाहार्थं निरन्तरं महत्वपूर्णं प्रयत्नं करणीयः, येन अस्माकं विश्वविद्यालयस्य सर्वदा अग्रगण्यो विराजेत्। विश्वविद्यालयः सर्वदा अग्रगण्यो विराजेत्। देशे सर्वत्र क्रियान्विता नूतनराष्ट्रीयशिक्षानीतिः अस्माकं विश्वविद्यालये अपि क्रियान्विता अस्ति। उपाधिद्वयप्राप्ति सौविध्यम् अन्तर्वर्षीय अध्ययनमिति महत्वपूर्णम् अंशौ एतौ द्वौ अपि छात्राणां समृद्धौ कारणभूतौ भविष्यतः। विविधविषयेषु संस्कृतभाषायां विद्यमानस्य ज्ञाननिधेः अन्तर्विषय प्रणाल्याः संस्कृतेतरविश्वविद्यालयैः सह मिलित्वा अध्ययनस्य आवश्यकता वर्तते। सा एव भारतीयज्ञानपरम्परायाः केन्द्रबिन्दुरूपेण आनेतुम् आधारभूता प्रणाली भविष्यति। वयं जानीमः यत् व्यक्तिगतलाभार्थं विहितैः कार्यैः प्रकृतेः शोषणस्य प्रभावेन पर्यावरणस्य क्षयस्य कारणेन वैश्विकतापः प्रवर्धते। अस्माकं ऋषयः सम्यक् उपदेशं दत्तवन्तः यत् लोभो न कर्तव्यः इति। यथा ईशावास्यमिदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीता मा कस्यचित् धनम्। सर्वेषाम् आवश्यकतायाः पूर्तये जगति पर्याप्ता।
किन्तु सर्वेषां लोभस्य कृते न इति वचनम् अद्य पूर्वपेक्षया दृढतरं प्रतिभाति। अधुना भारतीयज्ञानपरम्परायाः अत्यन्तं महत्त्वमस्ति। अस्माकं सौभाग्यमस्ति यत् अस्माकं प्राचीनग्रन्थेषु या प्रज्ञा वर्तते ताम् अद्यतनजगति व्यवहारे आनेतुम् अवसरः प्राप्तः। तदनुगुणम् अस्माभिः पाठ्यक्रमस्य संशोधनार्थमपि यथाशक्ति प्रयत्नः करणीयः, येन विविधविषयेषु भारतीयज्ञानस्य समावेशेन सम्प्रति शिक्षायां वर्धमानाम् आवश्यकतां पूरयितुं योगदानं कर्तुं समर्थाः भवेम। अस्माकम् अध्यापकसङ्कायः अस्यां दिशि कार्यं करिष्यति इति मम विश्वासः। परन्तु इदानीम् इदम् अत्यावश्यकं यत् अस्मिन् विश्वविद्यालये अस्माकं बीजभूतं कार्यम् अस्माकं शास्त्रज्ञानस्य प्रसारणपरम्परायाः संरक्षणमेव अस्ति। तत् कदापि परित्यक्तुं विस्मर्तुं वा न शक्यते। तत्र विप्रतिपक्षः भवितुं न अर्हति। अतः अस्माकं विश्वविद्यालयस्य शास्त्राणां शिक्षणस्य संरक्षणस्य च प्रमुखकेन्द्रत्वेन स्थितौ बलं हर्तुं न्यूनीकर्तुं वा कोऽपि प्रयासः न करणीयः। अन्यविषयाणाम् अध्ययनं महत्त्वपूर्णं, किन्तु ते विषयाः मूलविषयस्य अधीनाः शास्त्राणां गहन अध्ययने फलप्रदाः च भवेयुः। एष विषयः सर्वैरपि स्वीकृतः वर्तते इत्यत्र मम संशयः। यदि एतत् सम्यक् अवगतं क्रियान्वितं च भवति तर्हि बहुविषयकम् अध्ययनात् शास्त्राणाम् अध्ययनं संरक्षणं च क्षीणम् आप्नोति इति आशंका एव न उत्पद्यते। अहं सर्वान् सम्प्रेरयामि यत् अस्माकं विश्वविद्यालये विषयाध्ययनपाठक्रमं निस्सङ्कोचं क्रियान्वयनं कुर्मः, येन अस्माकं छात्राणां सामर्थ्यं वर्धनं भविष्यति। संस्कृत अध्ययनजगति अस्माकं स्थितिः सुदृढा भविष्यति। एष वचोभिः सर्वे स्वजीवने समृद्धिं प्राप्नुवन्तु इति आशासे। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। संप्रति भारत देश के परम वंदनीय महामहिम उपराष्ट्रपति श्री जगदीप धनखड़ जी आपको दीक्षांत भाषण हेतु आदरपूर्वक आमंत्रित करता हूं। Honorable Chancellor of National Sanskrit University, Sri N. Gopala Swamiji, a distinguished administrator, he glorified the position of Chief Election Commissioner of India. This university is indeed lucky to have such an illustrious man as Chancellor. He is fully committed to the cause of Sanskrit. He is in mission mode and working with passion. The central government thought it fit to constitute a committee, and that under his able chairmanship is doing great job. Professor G.S.R. Krishnamurthy, Vice Chancellor, National Sanskrit University, a scholar, a man coming to nearly 4 decades of his experience, authored 10 original books, made a great name. His simplicity, his modesty is disarming, and that is reflective of his rich knowledge and experience. You are lucky to be trained by him, and I have no doubt he must be getting best out of you.
A simple man is a hard taskmaster. While you are here, you may remember for some pain he might have given to you. But rest of your life, that pain will be sweet pain. You will remember him all your life. Professor Shantanu Bhattacharya, Director, Indian Institute of Science, Education and Research, Tirupati. He belongs to state of West Bengal, therefore namaskar. And I have to say so, I have been Governor State of West Bengal. I never forget that period. He has many accolades in his line. If I keep on counting them, I'll keep on counting them. But to name just one, Shanti Swarup Bhatnagar Prize, he got. He had a stint in postdoctoral study with Nobel laureate Har Gobind Khurana. And friends, anything from West Bengal is soothing to my ears and sandesh to me, as sweet as anything else. Distinguished faculty members, you can't be what you are today without them. They worked very hard to make you what you are. It was such a soothing and enlightening experience for me when Gopala Swamiji told me the moment you enter these premises, your dialogue, discourse, contribution, thought process is only in Sanskrit. This is a unique feature of this university. Your faculty members will have imbibed in you a deep cultural value. You have to sustain and enhance it all your lives. Members of the staff of the university, they are always very important. They make our life simple, productive. Well, why I am here, my dear students, for you? Sorry for coming late. I think that is due, overdue. Ladies and gentlemen, good afternoon to all. Greetings to all. I am indeed overwhelmed by being with you all in these sublime proceedings, sublime situations. I landed in Tirupati, had darshan at the temple. Friends, it is at Tirupati one comes closest to divinity, spirituality and sublimity. I experienced this at darshan. I felt blessed and sought bliss for all. I am honored to be here at this third convocation. Your motto, Tamso Ma Jyotirmukhay, lead me into light from darkness. This is motivational, inspirational. It is in sync with our civilizational ethos. It captures a sense of life. You have to live up to this motto. पिछले 4 दशकों में तिरुमला पर्वत के तल पर स्थित राष्ट्रीय संस्कृत विद्यापीठ संस्कृत भाषा और विशेषकर पारंपरिक शास्त्रों के अध्ययन और अध्यापन का विशिष्ट केंद्र रहा है. This place is unique for this particular domain. मेरा ज़्यादा लगाव न्याय क्षेत्र से रहा है. अब मेरा लगाव संसद से रहा है. जब मैं दोनों की तरफ देखता हूँ तो इस विश्वविद्यालय की याद आना स्वाभाविक है. विद्यापीठ के अध्यक्षों में कौन कौन है? भारत के पूर्व मुख्य न्यायाधीश पतंजलि शास्त्री,
प्रसिद्ध प्राच्यविद पी राघवन और लोकसभा के पूर्व अध्यक्ष श्री एम अनंतशयनम अयंगर, और आज वर्तमान में विश्वविद्यालय को अनुभवी और योग्य पद्म भूषण श्री एन गोपाल स्वामी का मार्गदर्शन प्राप्त हो रहा है। Friends, this is my second encounter with Gopala Swami ji. I have had only two, this one and earlier one. The earlier one was in the city of Kolkata, National Law University, Juridical Sciences. The subject was tough. It was Malimat Committee, am I right, sir? And the Home Secretary then was in company of CBI Director Mr. P.C. Sharma. Both were tied to their protocol. Everything was left to me to speak about the nuances of Malimat Committee. I then tested his intellect, his depth, his exposure, his commitment to duty, and how straightforward he was. His ethical standards are worth emulation, and you all, I am sure, will draw lessons. I extend my congratulations to all the graduating students. You have received your degrees today. This is a significant day in your life. It is a cornerstone, major milestone for you, your parents, your friends, your teachers. You will now take a big leap in the larger world. You are lucky to be taking a leap at a time when Bharat is on the rise. The rise is unstoppable. We are heading towards global power. You are fortunate. I commend each of you for your dedication, hard work, and scholarly pursuit of Sanskrit knowledge. अमृत काल में जो हो रहा है दीक्षांत समारोह और भी महत्वपूर्ण है। यहाँ से स्नातक होने का कुछ अर्थ है, कुछ नए मायने हैं, कुछ नए मापदंड हैं। पूरी दुनिया में संस्कृत भाषा का आपको दूत बनना है। संस्कृत देव भाषा और विश्व की प्रथम भाषा है, हमारे वेदों की भाषा है। यह दिव्य और समृद्ध भाषा है। ऐतिहासिक दृष्टि से संस्कृत सभी भाषाओं की जननी है। और सबसे महत्वपूर्ण, जिसको आज तकनीकी दुनिया समझ रही है, संस्कृत वो भाषा है जिसमें शब्दों का क्रम अर्थ को प्रभावित नहीं करता, जिसकी वजह से यह सर्वश्रेष्ठ भाषा मानी जाती है। हमारे संविधान में सदियों पुरानी सांस्कृतिक अनुभवों और मूल्यों का सार है। संविधान ने भारतीय भाषाई विविधता और इसकी गौरवशाली इतिहास को समझा है। स्थानीय संस्कारों का सर्जन करना हमारी भाषाएं हमें सिखाती हैं। अपनी भाषाओं को, अपने साहित्य को जीवित रखना, जीवंत रखना हमारा लक्ष्य होना चाहिए। कोई दुनिया का देश भारत जैसा नहीं है जहां इतनी भाषाओं का सौभाग्य हमको प्राप्त है। भारत के संविधान में 22 भाषाओं को मान्यता दी गई है। संस्कृत, तमिल, तेलुगु, कन्नड़, मलयालम, उड़िया जैसी प्राचीन भाषाओं को एक नया दर्जा दिया गया है, क्लासिकल लैंग्वेज का दर्जा दिया गया है। फ्रेंड्स, Sanskrit is rightly taken as the mother of many Indian languages. It occupies a unique position in India's linguistic evolution. Despite vast diversity of Indian languages, there exists inherent linguistic and literary unity. With these richly profound languages, and friends, they serve as a great unifying factor. Throughout history,
There has been a constructive interaction among Indian languages and their literature. The grammar, structure, and vocabulary of Sanskrit have significantly influenced and enriched Hindi, numerous other Indian languages, as well as tongues spoken across Southeast Asia. This exemplifies the profound impact Sanskrit has in this region's linguistic landscape. पर एक चिंतन की बात है जिस पर मंथन होना चाहिए। कोई भी भाषा तभी जीवित रहती है जब समाज में उसका उपयोग हो। उपयोग नहीं होगा तो लुप्त हो जाएगी। आवश्यकता है उसमें साहित्य लिखा जाए, उसे प्रासंगिक बनाया जाए। संस्कृत के उपयोग में बढ़ोतरी की सामयिक आवश्यकता है। आप सब इसमें सक्षम हैं, ये आपका लक्ष्य होना चाहिए। Friends, as India is poised to play a big role on the world stage, it requires an education system that would cater not only to local needs but also global requirements. We are fast heading in that direction. शिक्षा नीति विकास और विरासत के बीच संतुलन बनाने का एक सार्थक प्रयास भारत में हो चुका है। संस्कृत भारतीय समाज के जीवन दर्शन का आधार रही है। जो संस्कृत नहीं जानते हैं वो भी संस्कृत का लाभ लेते हैं, संस्कृत से प्रभावित होते हैं। सत्यमेव जयते सबके मन में है। ये तो धर्मस्थो जय है, ऐसे आदर्श वाक्य संस्कृत ग्रंथों से प्रेरित हैं। भगवद गीता ने अनेक महापुरुषों को मार्गदर्शन किया। वसुदेव कुटुंबकम भारत के वैश्विक दर्शन का सार है। Just reflect what happened last year. We hosted successfully G20. What was its motto? One earth, one family, one future. This emanates from Vasudev Kutumbakam. The entire world has embraced it. That was an occasion when the entire world was surprised, enlightened, and stunned at the rich historical worth of Bharat. Its civilizational ethos of 5,000 years. You must have all have relished the Prime Minister of this country receiving foreign dignitaries, and what was the backdrop? संस्कृत साहित्य मानवता की धरोहर है। आज के दिन हम देख रहे हैं तकनीकी युग है। Disruptive technologies have made inroads in our life. We have to contend with them. पर कहा गया है यदि अगर कोई एक भाषा तकनीक के काम आ सकती है, one language which can uniquely fit in without error in technological science of all kinds is Sanskrit language. It is the only language whose expression, orientation does not lend to two meanings. And that is most quintessential requirement of technology on critical occasions. I am so happy. A revolutionary step was taken in 2020, belatedly, because Sanskrit finds reflection in our Indian Constitution. But to nurture Sanskrit, to develop Sanskrit in the national education policy of 2020, learning of Sanskrit as an option at school level as part of three-language formula has been accepted. But to give it cutting edge,
to make it a successful event, to realize it on the ground, there is need. The Sanskrit textbooks should be written in simple standard Sanskrit. Because right now there is a fear. Learning Sanskrit is difficult. Speaking Sanskrit is difficult. Let me tell you, friends, whenever in life you are at crossroads that this job is difficult, it is difficult as long as we don't tackle it. Then it becomes soothing, seamless, enjoyable. For Sanskrit, it is all the more. शिक्षा नीति हमारी सांस्कृतिक, साहित्यिक, शिल्प, बौद्धिक विरासत का संरक्षण कर रही है। 3 दशक के बाद इसका निर्माण हुआ है। Stakeholders in thousands, their inputs were taken and then it was evolved. आज के दिन जब देखता हूँ, देश विदेश में जाता हूँ और सोशल मीडिया पर देखता हूँ, अनेक देशों में संस्कृत का प्रचार हो रहा है। संस्कृत में बोलचाल हो रही है। जब और जगह लगाव बढ़ रहा है, संस्कृत तो हमारी है। संस्कृत हमारी संस्कृति को हमें दिखाती है। हमारी संस्कृति कितनी विशाल है, ये संस्कृत से हमें पता लगता है। हमें बहुत प्रयास करना चाहिए। हमारे लिए स्वाभाविक कृत्य है, ये राष्ट्रीय प्राथमिकता होनी चाहिए। ये मेरा अनुरोध है, जिसमें आप लोगों का बहुत बड़ा योगदान है। फ्रेंड्स, संस्कृत इज अ यूनिक लैंग्वेज. Sanskrit inheres a rich and diverse literary corpus, encompassing not just religious and philosophical texts, but also secular works in medicine, drama, music, and even science. If you go into that area, you will find mine store of knowledge. Our texts in Sanskrit are repository of wisdom of centuries, not available anywhere else. This vast vocabulary facilitated the expression of everything from Vedas to epics like Ramayana and even practical guides like Arthashastra. Friend, despite this breadth, Sanskrit's integration into the mainstream education remains limited, not very enthused. It is not getting the kind of traction and attention it should get. High time for us to focus on it. It is being hindered by colonial mindset. Our constitution has a prescription, and that tilts in favor of Sanskrit. We must follow it. भारतीय ज्ञान परंपरा को पुनर्जीवित करने और उस पर अनुसंधान करने के लिए आप जैसी संस्थानों की महत्वपूर्ण भूमिका है और आप इसको बखूबी निभा रहे हैं। मेरा अनुरोध रहेगा, बदलते हुए तकनीकी युग को देखते हुए संस्कृत की मूल पांडुलिपियों को आप पढ़ सकते हैं, उनका सही अनुवाद और भावार्थ बता सकते हैं, अन्य भाषाओं में उनका अनुवाद कर सकते हैं, जिससे सभी भारतीय भाषाओं के प्राचीन ग्रंथों और उनमें निहित ज्ञान पर गहन शोध किया जा सके। जहाँ जहाँ हम लोगों ने ध्यान दिया, भारतीयों ने श्रेष्ठतम कार्य कर कर दिखाया है। शिक्षा हो, अर्थव्यवस्था हो, राष्ट्रीय स्तर पर नहीं, विश्व स्तर पर। मेरा यह भी आग्रह होगा कि प्राचीन ग्रंथों की पांडुलिपियों और बेस कीमती मूल प्रतियों का डिजिटल फॉर्मेट में संरक्षित करने के लिए विद्यार्थियों को डिजिटल टेक्नोलॉजी से प्रशिक्षित होना चाहिए। ऐसा करने के लिए आपको जो नेतृत्व आज मिल रहा है,
आप सौभाग्यशाली हैं. Your chancellor and your vice chancellor, they constitute a team that will give results not in arithmetic form, but in geometric form. And therefore come forward, do everything you can to see that unique language, Sanskrit, blossoms, flourishes, and becomes a way of life with us. Sanskrit, friends, is language of divinity. In the pursuit of spirituality and wish to connect with divine, this is a sacred bridge. You will not find any other language doing it. भारतीय परंपरा में यह मान्यता रही है कि ब्रह्मांड की उत्पत्ति स्वर और नाद से हुई है. संस्कृत में शब्द ही नहीं बल्कि स्वर और उनके उच्चारण का भी महत्व है. ओम, वातावरण ही बदल जाता है. देखिए, किसी भाषा में इतनी ताकत नहीं है. Sanskrit, to the extent language is concerned, is possessed of nuclear potency. We have to exploit it. A nation with 1.4 billion people, a nation that is vibrant democracy, a nation that is a global economy at number 5, shortly in 2 years to be global economy at number 3, a nation that has done wonders in space, Chandrayaan 3, on land and sea. We only have to make it an agenda and execute it. It is implementable, it is achievable, it is in national interest, and it will give a different kind of global rise. The resonant chants of the Vedas, go to any place, a person may not know Sanskrit. When there is resonation of Vedic chants, hymns of Upanishads, and mantras recited in temples, all infuse an atmosphere that is wholesome, serene, transcendental, because it is in Sanskrit. As a leading Sanskrit university, with rare combination of leadership, you are uniquely positioned to champion Indian knowledge system in higher education. I know your curricula is excellent. It is language of your transaction when you are on the campus. Your discourse is in Sanskrit, your thought process is in Sanskrit. But you will have to be a little more innovative also. Foster interdisciplinary research so that gap can be bridged between Sanskrit's rich heritage and modern academic needs. Let Sanskrit's sacred language not only connect us to divine, but also illuminate the path towards a more holistic understanding of the world. Friends, in today's whirlwind, disturbed world, chaotic world, conflagrations are there, situations are bothersome. India is a shining land. But Sanskrit offers unique intellectual rigor, spiritual serenity, and a deeper connection to oneself and the world. I think it will be appropriate to say Sanskrit is cultural anchor to the civilization and humanity in a storm. Congratulations to graduates. Carry Sanskrit's legacy, not just academic knowledge, but a path to transformation. Become ambassadors for this invaluable heritage, ensuring its treasures reach future generations. Studying Sanskrit, my dear friends, young boys and girls, is much beyond academics. It is a journey of self-discovery and enlightenment. People look for what? Satisfaction, happiness. Sanskrit is a mechanism and medium to secure it. All go in for it. You are better positioned to achieve it. Our ancient verses hold not just intellectual insights, they are full of intellectual depth, but they are beyond that. These are a path to understanding life, its mysteries,
and our place in the world. Friends, what our philosophy is, in nutshell, it is universal gospel of Sanatana Dharma. Go to any part of our cultural essence, you will find it. May the wisdom of Sanskrit continue to illuminate our minds and hearts, guiding us towards a path of enlightenment and spiritual fulfillment. People care for heart, people care for mind, but when you have to care for your soul, then you remember Sanskrit. Then you remember our civilizational depth. Then you remember spirituality. Sanskrit is a medium to take you to that place. Friends, at this juncture in your life, when you are going to take a big leap, I wish to extend my heartfelt congratulations. Your dedication and perseverance have led you to this momentous milestone. As you step into the world beyond this compass, armed with knowledge of Sanskrit, remember that you carry a torch-bearer of ancient legacy. It's a major statement, not small. Not many can claim that. One that is not merely academic, but profoundly transformative. Friends, I urge you all to become flag bearers of Sanskrit language. Be its champions, be its custodians. Let us strive to preserve and propagate this invaluable heritage, ensuring that future generations inherit the treasure of our linguistic and spiritual legacy. Let us act as worthy trustees of Sanskrit language and our civilization, and we pass on to future generations by adding value to it. Once again, congratulations. Thank you for your patience and time. Jai Hind. कुलाधिपतीन् सम्प्रार्थये तत्र भवतः मुख्यातिथिवर्यान् उपराष्ट्रपतिमहोदयान् श्री जगदीप धनकड् महोदयान् तथा तेषां धर्मपत्नीः डॉक्टर श्रीमती सुदेश धनकड् महोदयाः च सम्मानयितुम्। अब माननीय कुलाधिपति महोदय जी से सादर अनुरोध है कि वे पूजनीय मुख्यातिथि श्री जगदीप धनकड् महोदय जी का एवं उनकी धर्मपत्नी डॉक्टर श्रीमती सुदेश धनकड् महोदया जी का सम्मान करें। संप्रति राष्ट्रगानं भवति, सर्वे उत्तिष्ठन्तु। संप्रति राष्ट्रगान संपन्न होगा, सब खड़े रहे।
संप्रति मुख्य अतिथियों का प्रस्थान होगा। उनका गौरव सूचना के लिए कृपया सब खड़े रहे। अयं कार्यक्रमः अनुवर्तते। छात्राः सर्वेपि अत्रैव तिष्ठन्तु। अस्माकम् अध्यापकाः अपि अत्रैव तिष्ठन्तु। अग्रेपि कार्यक्रमः अस्ति। सर्वे अत्रैव तिष्ठन्तु। छात्राः कुत्रापि मा गच्छन्तु कृपया। अस्माकम् अध्यापकाः अपि कुत्रापि मा गच्छन्तु। महामहिमशालिनः उपराष्ट्रपतिमहोदयाः श्री जगदीप धनकड् महोदयाः दीक्षांत भाषणं विधाय अस्मान् अनुगृहीतवन्तः इति वयं सर्वेपि धन्यधन्याः। अस्माकं कुलाधिपतयः कुलपतयः अपि तत्र गत्वा तेषां सम्मानमपि कृत्वा आगच्छन्ति। तावत्पर्यन्तम् अस्माकं विश्वविद्यालयस्य कुलसचिवाः एवं विश्वविद्यालयस्य परीक्षानियन्त्रकाः एवं मुख्य अतिथिरूपेण आगताः दिनेश कामत् महोदयाः सा दक्षिणामूर्ति गारु अस्माकं संकाय प्रमुखाः एवं तत्र वित्ताधिकारी ईसी मेंबर एते सर्वेपि उपरि बहवः गच्छन्तः सन्ति। कृपया मा गच्छन्तु। राजगोपालन् महोदयः एकवारं पश्यन्तु। अस्माकं ये भवन्ति ते सर्वेपि अतः सर्वे अत्रैव तिष्ठन्तु। कृपया 45 मिनिट्स् मध्ये आगच्छन्तु। सर् सी महोदय आगच्छन्तु। अकाडेमिक् डीन् महोदयाः एवं वेदवेदाङ्गसङ्काय प्रमुखाः दर्शनसङ्काय प्रमुखाः शिक्षासङ्काय प्रमुखाः अत्यन्तं यशस्वितया अस्माकं दीक्षान्तसमारोहः सुसम्पन्नः इति अस्माकं महान् आनन्दः जायते। दिनेश कामत् महोदयानपि उपरि मञ्चम् अलङ्कर्तुम् अनुरुन्धे। अस्माकं कुलाधिपतयः उपरि आगच्छन्तः सन्ति। अस्माकं कुलपतयः अस्माकं कुलसचिवाः शन्तनु भट्टाचार्य महोदय मंगलादीनि मंगलमध्यानि मंगलान्तानि च शास्त्राणि प्रथन्ते इत्युक्तया रीत्या अस्य कार्यक्रमस्य अनुवर्तनं भवति। अधुना विश्वविद्यालये प्रार्थनां करोति कुमारी वसुप्रदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा
तस्मै श्रीगुरवे नमः। यं शैवासमुपासते शिव इति ब्रह्मेति वेदान्तिनो, बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः, अर्हन्नित्यत जैनशासनरताः कर्मेति मीमांसकाः। सोऽयं वो विदधातु वाञ्छितफलं, त्रैलोक्यनाथो हरिः। ईशानां जगतोऽस्य वेङ्कटपतेः, विष्णोः परां प्रेयसीं, तद्वक्षस्थलनित्यवासरसिकां तक्षान्ति संवर्धिनीं। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं, वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं। समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं, श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीम्। विना वेङ्कटेशं न नाथो न नाथः, सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। श्रीमन् कृपाजलनिधे कृतसर्वलोक, सर्वज्ञशक्तनतवत्सल सर्वशेषिन्, स्वामिन् सुशील सुलभाश्रितपारिजात। श्रीवेङ्कटेश चरणो शरणं प्रपद्ये, श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। सर्वेऽपि सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्माकं भारतीय ज्ञान परंपरा विषये IKS इंडियन नॉलेज सिस्टम संस्कृत भाषा प्रचाराय शास्त्र परिरक्षणाय अनुवादकलायाः प्रोत्साहनाय समाज चेतनाय च केचन ग्रन्थाः प्रकाशिताः सन्ति। अहम् अनुरुन्धे तत्र भवतः अस्माकं कुलाधिपतिवर्यान् एवं श्री दिनेश कामत महोदयाञ्च ग्रन्थानां तत्र लोकार्पणं कुर्वन्तु इति। आदौ अवयवः व्याख्यासहितः पुनः मुद्रापितः, व्याख्यातारः पद्मभूषणाः NSR ताताचार्यवर्याः, सम्पादकः आचार्यः KE देवनाथन् महोदयः। सम्पादकाः अपि आगताः, तेषां कृते एकां अहम् अतिथीन् अनुरुन्धे सम्पादकानां सम्माननार्थम्।
आचार्याः के देवनाथन् महोदयः, अग्रे वैदिकविश्वविद्यालयस्य कुलपतिचराः भवन्ति एवं कर्नाटकसंस्कृतविश्वविद्यालयस्य कुलपतिचराः भवन्ति आचार्यः के देवनाथन् महोदयः। द्वितीयं पुस्तकं भवति किरातार्जुनीयं। व्याख्यातारः आचार्याः कोम्पल्ल रामसुरुणान महोदयाः। आङ्ग्लानुवादः श्री परिमि रविः इति। तौ द्वावपि महोदयेन नागतवन्तौ। छात्राः किमर्थं गच्छन्ति इति न ज्ञायते, कृपया उपविशन्तु इति उक्तम् अस्माभिः। संस्कारवन्तः भवन्ति, किमर्थं गच्छन्ति भवन्तः? अत्रैव उपविशन्तु। नारायण नम्बूद्रि सर्वान् अन्तः प्रेषयतु भोः। तृतीयं पुस्तकं भवति एक्स्ट्राक्षन् आफ् मल्टीवर्क्स् एक्स्प्रेशन्स् फार् संस्कृत। रैटर अवर रजिस्ट्रार प्रोफेसर आर.जे. रमाश्री। छात्राः करताडनमपि न कुर्वन्ति वा इति आश्चर्यं मम। गोल्ड मेडल प्राप्तवन्तः। रमाश्री महाभागानां सम्मानम्। कुलाधिपतयः चतुर्थं पुस्तकम् औषधकल्पः। आयुर्वेदसम्बद्धः अज्ञातकर्तृकः। सम्पादकः आचार्यः शिवरामभट्टः। आङ्ग्ल आन्ध्रभाषयोः अनुवादकः डॉक्टर एस पवनकुमारः। उभावपि तत्र मंचस्य उपरि आगन्तुं सम्माननं प्राप्नुवन्तु। शिवराम भट्ट महोदयः आगच्छन्तु। एवं डॉक्टर एस पवन कुमारः अपि अत्र आगच्छन्। पंचमं पुस्तकम् अक्षयदीप्तिः कन्नडमूलं। श्री विश्वेश्वर भट्ट महोदयः। संस्कृत अनुवादिका भवति डॉक्टर नागरत्न हेगडे महाभागा। आगच्छन्तु उपरि। षष्ठं पुस्तकं भवति श्री तिरुप्पाणाळ्वार् चरितं मुनिवाहनः लघुरूपकं। तेलुगुमूलं पद्मश्री आचार्यः कुलकुलुरि इनाक् महोदयः। संस्कृत अनुवादकः आचार्यः GSR कृष्णमूर्ति महोदयः अस्माकं कुलपतिवर्य। षष्ठं पुस्तकं तिरुप्पाणाळ्वार् चरितं।
महान् धन्यवादः सर्वेषाम् आचार्याणां कृते। अधुना अहं सम्प्रार्थये शैक्षिकसङ्काय प्रमुखान् आचार्यान् टी वी राघवाचार्य महोदयान् शिष्टस्वर्णपदकभाजः उपस्थापयितुं मान्यान् कुलाधिपतींश्च सप्रश्रयमनुरुन्धे स्वर्णपदकप्रदानाय टी वी राघवाचार्य महोदय। छात्राः क्रमशः तत्र आगच्छन्तु। एक्सामिनेशन् सेक्षन् जनाः एवमेव आगत्य गच्छन्तु। नम्रता डोरा, श्रीमती श्रीमद्भागवतम वेंकटलक्ष्मी and श्रीमती श्रीमद्भागवतम लक्ष्मी नरसिंहाचार्य गोल्ड मेडल and NSQ gold medal. Next, K. Durga. K. Durga, Srimati Kamalamma and Sri Achyuta Devaraja Bhattar gold medal, Acharya Sahitya. Next, K. Shravani Reddy. K. Shravani Reddy, Varahamihira, Prashasti gold medal, Acharya Siddhanta Jyotisha and NSQ gold medal, Acharya Siddhanta Jyotisha. Next, Milu Burman. Milu Burman, Professor U. Shankar Bhatt gold medal, Acharya Sahitya, overall 5 paper highest. Next, Rani Putta, Uttama Yoga Sadhaka gold medal, PG diploma in Yoga Vijnana. Next, Rohit Sahu, Professor T.S. Gangadharan Memorial Cash Prize, Shastri Vyakarana. Parankusam Sriharshini. Next, Parankusam Sriharshini. Sri Pandita Vedantam Jagannadhacharya Swami and Sri Lakshmi Narasimha gold medal, Shastri Agama and Akella Krishna Shastri and Manorama gold medal. Next, Vikas Kumar Pandey, Vamparala Satyanarayana Murthy and Subbalakshmi gold medal, Shastri Vedabhashyam first rank.
నెక్స్ట్ కేటీ లక్ష్మీ నరసింహసాయి ఈశ్వర్ వర్మ. కేటీ లక్ష్మీ నరసింహ సాయి ఈశ్వర్ వర్మ, ఆకెళ్ళ వెంకటేశ్వరరావు అండ్ బాల త్రిపుర సుందరి గోల్డ్ మెడల్ ఆచార్య వేదభాష్యం ఫస్ట్ ర్యాంక్, ఎన్ఎస్యు గోల్డ్ మెడల్ ఆచార్య వేదభాష్యం. కథక్ ఋషికేశ్ అభయరావు, బ్రహ్మశ్రీ గోడా సుబ్రహ్మణ్య శాస్త్రి మెమోరియల్ క్యాష్ ప్రైజ్ ఆచార్య అద్వైత వేదాంత అద్వైత సిద్ధి స్పెషల్. నెక్స్ట్ ఎం అఖిల్, డాక్టర్ మల్లాజ్ దక్షిణామూర్తి బాలసుబ్రహ్మణ్యం గోల్డ్ మెడల్, ది బెస్ట్ అండ్ డైనమిక్ స్టూడెంట్ గోల్డ్ మెడల్ శాస్త్రీ లెవెల్. నెక్స్ట్ సమర్ రాయ్, శ్రీమతి మేడి లీలావతమ్మ గోల్డ్ మెడల్ సమ్మానిత శాస్త్రి సాహిత్య. చెప్పగా ముందు నెక్స్ట్ ఆదిత్య శంకర్ పండా, ఎన్ఎస్యు గోల్డ్ మెడల్ ఆచార్య ఫలిత జ్యోతిష. నెక్స్ట్ సత్యదేవ్ మహాకుండ్, ఎన్ఎస్యు గోల్డ్ మెడల్ ఆచార్య పురాణితిహాస. నెక్స్ట్ రాహుల్ శర్మ, ఎన్ఎస్యు గోల్డ్ మెడల్ ఆచార్య సాంఖ్యయోగ. నెక్స్ట్ అక్షయ గడ్డం, ఎన్ఎస్యు గోల్డ్ మెడల్ బిఎస్సి కంప్యూటర్. నెక్స్ట్ ఇందుపూరు నిత్యశ్రీ, ఎన్ఎస్యు గోల్డ్ మెడల్ బిఎస్సి యోగా. నెక్స్ట్ ఎం లావణ్య, ఎన్ఎస్యు గోల్డ్ మెడల్ ఎంఏ హిందీ. వి రూపికా ప్రియతం, ఎన్ఎస్యు గోల్డ్ మెడల్ ఎంఎస్సి ఇన్ కంప్యూటర్ సైన్స్ అండ్ లాంగ్వేజ్ టెక్నాలజీ. నెక్స్ట్ పెద్దమల్లి కీర్తి, ఎన్ఎస్యు గోల్డ్ మెడల్ ఎంఎస్సి యోగా థెరపీ. పెద్దమల్లి కీర్తి. छात्राः सर्वेपि किञ्चित् क्षमया अनन्तरम् एकवारम् एग्जाम् सेक्षन् तत्र गच्छन्तु.
परिवर्तनमस्ति चेत् सर्वं तत्र कुर्वन्तु, अत्र चर्चा मास्तु। अधुना अहं सम्प्रार्थये साहित्य संस्कृति संकाय प्रमुखाम् आचार्यां श्री ललिताराणी महोदयां साहित्य संस्कृति विद्यावारिधि छात्रान् उपस्थापयितुम् एवं अस्माकं कुलाधिपतीन् अन्यांश्च मुख्यातिथीन् अनुरुन्धे तेषां सर्वेषामपि तत्र सम्मानं कुर्वन्तु। सर्वेपि शोधच्छात्राः साहित्य संस्कृति संकाय अंतर्गताः सावधानतया आगच्छन्तु। मिथुनकुमार शतपथी साहित्य विभागः मार्गदर्शकः आचार्य GSR कृष्णमूर्ति। पन्ना रामांजनेयुलु साहित्य विभागः मार्गदर्शकाः आचार्य राणी सदाशिवमूर्ति। पायल महापात्र साहित्य विभागः डॉक्टर भारतभूषण रथ मार्गदर्शकः। सुचिस्मिता पाडी साहित्य विभागः मार्गदर्शकः प्रोफेसर GSR कृष्णमूर्ति। अनिता बिस्वाल साहित्य विभागः मार्गदर्शकः आचार्य G शंकर नारायण। जशोवंत कलसाई पुराण इतिहास विभागः आचार्य VS विष्णु भट्टाचार्य महोदयस्य मार्गनिर्देशने। रामकृष्ण साहू साहित्य विभागः आचार्य K राजगोपालन मार्गदर्शने। देवनाथ साहित्य विभागः मार्गदर्शकाः डॉक्टर ज्ञानरंजन पांडा। प्रबीर दल संशोधन प्रकाशन विभागः मार्गदर्शकः डॉक्टर राजेश मीना। शुभो बारिक साहित्य विभागः मार्गदर्शकः आचार्य सत्यनारायण आचार्य। लोकनाथ दास साहित्य विभागः मार्गदर्शिका डॉक्टर K लीना चंद्रा। ऐश्वर्या चौधरी साहित्य विभागः मार्गदर्शकः डॉक्टर ज्ञानरंजन पंडा। कोकन परमानिक साहित्य विभागः मार्गदर्शकः डॉक्टर भारतभूषण रथ। वी त्रयंबकम पुराण इतिहास विभागः मार्गदर्शिका डॉक्टर पारामिता पांडा। लोपामुद्रा सारंगी साहित्य विभागः
मार्गदर्शिका डॉक्टर के लीना चंद्र। एमजी नंदनराव पुराण इतिहास विभागः आचार्य मार्गदर्शकः आचार्य नारायणन महोदय। नवाजुद्दीन महाराणा साहित्य विभागः मार्गदर्शकः आचार्य के राजगोपालन। सैकत चक्रवर्ती साहित्य विभागः मार्गदर्शकः आचार्य सी रंगनाथन। प्रणति प्रवन पांडा संशोधक प्रकाशन विभागः मार्गदर्शकः आचार्य के सूर्यनारायण। जगदीश नस्कर संशोधन प्रकाशन विभागः मार्गदर्शकः डॉक्टर सोमनाथ दास। दिव्य ज्योति बेहरा साहित्य विभागः मार्गदर्शकः डॉक्टर प्रदीप कुमार बाग। धन्यवादः। रंगनाथन महोदय, रंगनाथन महोदय। महान् धन्यवादः। अधुना अहं कुलाधिपतिवर्यान् अनुरुन्धे दिनेश कामत् महोदयान् सम्मानयन्तु। छात्राणां कृते इदं निवेदनमस्ति, भवतां कुत्रापि क्लेशः न भवति, अनन्तरम् आगत्य किमपि अस्ति परिवर्तनं कुर्वन्तु। अधुना अहं सम्प्रार्थये दर्शनसङ्काय प्रमुखम् आचार्यं वी.एस्. विष्णुभट्टाचार्य महोदयं दर्शनसङ्काय विद्यावारिधि छात्रान् उपस्थापयितुं कुलाधिपतिनेव अनुरुन्धे पुनः एतेषां सर्वेषाम् उपाधिभाजां तत्र प्रमाणपत्र पुरस्सरं सम्माननार्थम्। अनंतपुरम महेश आगमशास्त्रं मार्गदर्शकाः डॉक्टर पीटीजी रंगरामानुजाचार्युलु। छात्राः तत्र मा तिष्ठन्तु, उपविशन्तु कृपया, कुत्रापि मा गच्छन्तु इति। गणेश्वर नायक न्यायशास्त्रं मार्गदर्शकाः आचार्य पीटीजी वै संपत् कुमाराचार्युलु महाभागाः। सोनालिन सामंत सांख्ययोग शास्त्रं मार्गदर्शकाः डॉक्टर डी ज्योति। मानवेंद्र मंडल अद्वैत वेदांत शास्त्रं मार्गदर्शकाः प्रोफेसर के गणपति भट्ट महाभागाः। ऋतुपर्ण गयेन अद्वैत वेदांत शास्त्रं मार्गदर्शकाः आचार्य के गणपति भट्ट महाभागाः। सबाना खातुन अद्वैत वेदांत शास्त्रं
मार्गदर्शकाः आचार्याः के गणपति भट्ट महाभागाः। गिरिजा शंकर होटा अद्वैत वेदांत शास्त्रम आचार्याः मार्गदर्शकाः आचार्याः के गणपति भट्ट महाभागाः। रूपश्री पंडा न्यायशास्त्रम मार्गदर्शकाः आचार्याः OS रामलाल शर्मा महाभागाः। छात्राः उपविशन्तु अत्रैव। धन्यवादाः। अहं सम्प्रार्थये वेदवेदाङ्गसङ्काय प्रमुखम् आचार्यं श्रीपादभट्टमहोदयं वेदवेदाङ्गसङ्काय विद्याभारती छात्रान् उपस्थापयितुं कुलाधिपतिवर्यान् अनुरुन्धे तेषां सर्वेषामपि तत्र दिव्येन्दुषित् व्याकरणे मार्गदर्शकाः डॉक्टर यशस्वी महोदयाः शीघ्रम् आगच्छन्तु। रवींद्र कुमार त्रिपाठी वेदभाष्ये मार्गदर्शकाः प्रोफेसर VS विष्णुभट्टाचार्य महोदयाः। अरविंद नायक व्याकरणे मार्गदर्शकाः डॉक्टर NRR ताताचार्य महोदयाः। राकेश कुमार व्याकरणे मार्गदर्शकाः डॉक्टर यशस्वी महोदयाः। गोविंद सोरेन व्याकरणे मार्गदर्शकाः संतोष बाजी महोदयाः। देवव्रत सरदार व्याकरणे डॉक्टर NRR ताताचार्य महोदयानां मार्गदर्शने। अर्चकम श्री विद्या अरविंद नायक व्याकरणे आगच्छतु भोः। तिष्ठ तत्र आगच्छ। अर्चकम श्री विद्या व्याकरणे आचार्याणां NRR ताताचार्य महोदयानां मार्गदर्शने। वीरभद्रप्प DS फलित ज्योतिषे आचार्य कृष्णेश्वर झा महोदयानां मार्गदर्शने। कोंककुमार स्वामी व्याकरणे मार्गदर्शकाः डॉक्टर यशस्वी महोदयाः। राजेश मंडल व्याकरणे आचार्य पंकज कुमार व्यास महोदयानां मार्गदर्शने। शुभंकर सामंत व्याकरणे प्रोफेसर पंकज कुमार व्यास महोदयानां मार्गदर्शने। मदन मुर्गी धर्मशास्त्रे आचार्य TV राघवाचार्य महोदयानां मार्गदर्शने। सौम्यरंजन महापात्र फलित ज्योतिषे आचार्य उन्नीकृष्णन महोदयानां मार्गदर्शने। अधुना अहं सम्प्रार्थये शिक्षा संकाय प्रमुखाम् आचार्यां N लता महोदयां शिक्षा संकाय विद्यावारिधि छात्रान् उपस्थापयितुं शिक्षा अशरफ अलम खान शिक्षा विभागे प्रोफेसर A सच्चिदानंद मूर्ति
श्रीमंतापहरी शिक्षाशास्त्रे प्रोफेसर प्रह्लादार जोशी, एवं श्रुति के बी शिक्षाशास्त्रे मार्गदर्शकः प्रोफेसर पी वेंकटराव। श्रुति के बी प्रोफेसर पी वेंकटराव मार्गदर्शने सलवाड़ी वसुधा शिक्षाशास्त्रे प्रोफेसर राधा गोविंद त्रिपाठी मार्गदर्शने प्रमोद कुमार दास शिक्षाशास्त्रे प्रोफेसर रजनीकांत शुक्ला मार्गदर्शने एवं सर्वेषां शिक्षाशास्त्र शिक्षेतरशास्त्र विद्यावादि उपाधि भागानां शुभाभिनन्दनानि उक्त्वा विरमामि। अधुना अहं कुलाधिपतिना अनुरुन्धे द्वयोः तत्र स्वर्णपदकदानाय रितेशा चक्रवर्ती गच्छतु। तेजस्वी लक्ष्मी नरसिंहम नेक्स्ट तेजस्वी लक्ष्मी नरसिंहम। तेजस्वी लक्ष्मी नरसिंहम। वेदप्रकाश बोरेकर इति एकः अस्माकं हिंदी विभागे विद्यते। तस्य पुस्तकस्य उन्मोचनार्थमहं कुलाधिपतीन् अनुरुन्धे शीघ्रं जल्दी आइए। जाइए आप। मान्याः कुलाधिपतयः अनुरुन्धे यत् दीक्षान्तसमारोहस्य समापनम् उद्घोषयन्तु इति। अहं राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन तृतीय दीक्षांत समारोहस्य समापनम् उद्घोषयामि। अधुना अहम् अस्माकं कुलपतिवर्यान् सम्प्रार्थये अद्यतन सभाध्यक्षान् अस्माकं कुलाधिपतिवर्यान् आचार्य एन् गोपालस्वामी वर्यान् सम्मानयतु।
सर्वे उत्तिष्ठन्तु शान्तिमन्त्रं पठामः अधुना सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शान्तिः। अधुना शोभायात्रा मंचस्थानां मान्यानां अतिथीनां निर्गमनं भवति। तेषां निर्गमनपर्यन्तं कृपया सर्वेपि स्वीयस्थानेषु उत्थाय तिष्ठन्तु इति प्रार्थना क्रियते। छात्राः एवमेव तिष्ठन्तु। अस्माकं क्रमशः यथा चलिकानि अन्नाराव भवन्तः प्रोसेशन् आसीत् तथैव सर्वेपि तत्रैव गच्छेयुः। तत्रैव गौन्स् इत्यादीनां तत्र विमोचनं भवति। गोल्ड मेडल ये प्राप्तवन्तः कैश प्राइज ये प्राप्तवन्तः ते अत्रैव तिष्ठन्तु। सर्वे एग्जामिनेशन् सेक्शन् आदौ गच्छन्तु। अधुनैव गच्छन्तु। अवगतम्? कंपल्सरी भवति। फोटो सेक्शन् अनन्तरं भवतु। कंपल्सरी भवति। भोः सर्वेपि गोल्ड मेडल इतस्ततः येषां जातं ते सर्वे तत्रैव गच्छन्ति।